बगलामुखी कवचम्। श्रीगणेशाय नमः। श्रीदेव्योवाच। राज्ञाम् मण्डलिका देवी बगलोपरि सर्पदाम् सवर्णानाम् महादेव धनविप्लुतचेतसाम् दुष्टसर्पादिजन्तूनाम् स्तम्भनम् वद शङ्कर। श्रीभैरव उवाच। पुराकृतयुगे देवी वातक्षोभ उपस्थिते महार्णवानामेकत्वे गते क्षोभम् भयम् ययुः। सेन्द्राः स वैष्णवाः सर्वे सभयम् मामुपस्थिताः। शिवशङ्कर रुद्रेश रक्षास्मान् शरणागतान्। महावातादिसंक्षोभ भयादस्मान् महार्णवात्। तच्छ्रुत्वाहम् महेशानि कवचम् पूर्वनिर्मितम् दत्तवान् सर्वदेवेभ्यो महाभयनिकृन्दनम्। कवचम् बगलामुख्याः शिवप्राणप्रदम् महत्। पूर्वभस्मासुरत्राशात्।